ॐ कात्यायनाय विद्महे कन्याकुमारि धीमहि तन्नो दुर्गे श्रीपाद श्रीनारायणपट्टपादविरचितश्रीपादशब्ददे ध्यानं दक्षादकः करपल्लवेलसतसिं दक्षोर्ध्वकेशूलिने वामो त्वे बलभोज्वलां कडितडन्यस्तान्यस्ताम्बुजां शूलाग्राहदकासरा सुरशिरो निष्ठां प्रहृष्टां सुरेर्जुष्टामिष्टबलप्रदां भगवति मुक्तिस्थलस्तां भजे यस्संवाहनलनोभिनः चूडश्य, हस्ताम्बुज स्पर्शेनापि च लोहितायति मुगुस्त्वत्पादपङ्केरुगं तेनैवो तदकासरासुरसिरशृङ्गाक्रसंचूर्णन प्राचण्यं तदनुष्ठितं किल कथं मुक्तिस्तलस्ते शिवे त्वत्पादं निजमस्तके कडयितुं के, के, के लोके जनाः किं किं नारचयन्ति दुश्चरदभश्चर्यासभद्यादिकं मन्ये दन्यतमं तु देवी महिषं वैरस्तयैव द्वया यण्मूग्ने स्वयमेव पादकहरं पादाम्बुजं पादितम् त्वत्पादाम्बुजमर्पितं क्व नु शिवे किं नुत्रयि मस्तके नित्यं तत्त्वविचारदत्तमनसां सित्ताम्बुजाक्रेषु वा किं वा द्वत्प्रणयप्रगोबविमन् मारारिमौलिस्थले किं प्रोत्कण्डितघोरसैरिव महादयत् येन्द्रमूर्तान्दरे त्वत्पादाञ्जलरूपकल्पलतिकाबालप्रबालद्वयं ये तावत्कलयन्ति जातो शिरसानं रेणकं प्रोज्ज्वलं ते हि देवि नन्दनवनग्रीडा पुनः स्वर्वल्ली तरुणप्रवालभरणं सेवानुरूपं बलं दावल्यं परिलाते पुरीपोरङ्गे नदुङ्गश्रिया किञ्ज श्यामलिमाभि कोमलतरे वात्येव गात्रे हरेः तत्तातृक् पदवी ममाभि जनयेत्यस्तोकसेवा रसा दारुण्यं तव लीयते चरणयोः कारुण्यमूर्ते शिवे आरुण्यं यदि तं दत्केचन हुस्तु गणितं बवारभरण्याखिलो बागतम् अन्ये माखिशमूर्तपेषलितं रक्तत्रवं मन्वते मन्येहं तु न देसो प्राहुः पद्मसमाश्रयं सदतृतिं द्वत्पादपद्माश्रया तन्दस्त्वत्पदबत्मवीक्षणवसात् कृष्णोऽपिनः यद्बद्मार्चन मामनन्दिसुति यो तारित्यविद्रावनम् मुक्ते क्षेत्रगदे भवानि तदपि द्वत्पादपद्माचनं पादं ते सरसिरुहदृहमिमं यत्सेवते पद्मभूः नूनं तस्वनिवासभङ्गजवर श्रीलङ्कनाशङ्कया गोविन्दोऽपि च वारिराषिदुहिदु वासब्जिया स्वस्यैवाग्रकरो गृहीत कमलत्राणाभिलाक्षेण वा सेवन्ते कुलसम्पते न कमयाः सीतां सवस्तपदम् दत्पाको ननु वीक्षते हि नितरामन्ये सुसीतां शुषु एको बालक एव देयातो ललाडात्मता मन्यो निर्मलमण्डलतसा मन्यो दुदन्यो गतो घोरम् पादसहस्रकं प्रकटयन्नासा सुपाशा वदित्वान्तं नो पुनरान्तरं शमयितुं शक्नोति शैलात्मजे त्वत्पाद विधयेन कोमलतरेणानेन